योऽन्तः प्रविश्य मम वाचम् इमां प्रसुप्ता सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादी प्राणान् नमो भगवते पुरुषाय तुभ्यं नमो भगवते पुरुषाय तुभ्यं। श्री गुरुभ्यो नमः। वंदे संस्कृत मातरम्। सर्वेषां शुभ सायं। नमांसि। अद्य आरंभे द्वित्राः प्रार्थितवन्तः द्वितीयांकस्य किं प्रधानांशान् उक्त्वा अनन्तरं तृतीय अंकं गच्छतु आरम्भं करोतु इति। अतः तद्दिने अन्ते कथामेकं कथनसमये एतद् विस्मृतवती। द्वितीयांकः प्रायः प्रथमांकस्य अनुवर्तनम् इव अस्ति यतः कथायाः अग्रिमभागं वयं पश्यामः। प्रधानतया तत्र मालविकायाः नाट्यप्रदर्शनम् एव। आकारेण यद्यपि ह्रस्वः अथवा लघुः अस्ति सत्वेन अतीव नाट्यशास्त्रस्य सारं तत्र द्रष्टुं शक्नुमः। परिव्राजिकायाः दक्षतया सा प्राश्निका इत्युक्ते तत्र निर्णायिका भूत्वा अत्यन्त उपयुक्त अंशान् सा कथयति। कालिदासः परिव्राजिका द्वारा नाट्यशास्त्रस्य सारं तत्र तस्याः द्वारा उक्तवान् अस्ति। परिव्राजिकायाः दक्षतां पश्यामः। अनन्तरं महाराजस्य सः मध्यस्थः तत्र he takes a neutral position here tathapi tasya twara anantaram yad yad malavika karoti yam yam cheshtam malavika karoti tat sarvam maharajah atmanam uddishya eva kritam iti tasyah shoka virahah va drashtum katarata va athava anantaram smitavadanam tasyah sarvam sah malavikayah manasi api मम विषये अनुरागः अस्ति इति चिन्तयितुं घटनाः पुष्टिं यच्छन्ति। धारिणी देवी तस्याः पात्रम् अत्र गाम्भीर्ययुतम् अस्ति तथापि तस्याः अधिकार किं सा परिजनाः इतोपि मम अधिकारे मम वचनमेव शृण्वन्ति इति अधिकारपूर्वकं सा वदति। किञ्चित् तस्याः ईर्ष्यामपि अत्र द्रष्टुं शक्नुमः। मध्ये मध्ये विदूषकम् उद्दिश्य यदा वदति अनन्तरं तद् कङ्कणं यदा खड्गं महाराजस्य कटकं यदा सः आकर्षितुम् इच्छति तदा सा वारयति एवम् अनन्तरं गणदासम् उद्दिश्य शिष्याम् अन्तः नयतु इति किञ्च एवं सूक्ष्मघटनाः धारिण्याः मनसि मालविकायाः विषये किम् अस्ति इति प्रेक्षकाणां मनसि किञ्चित् ईर्ष्या असूया स्वभावः ज्ञायन्ते ते सर्वे। अनन्तरं मालविका तु अत्र प्रधान यद्यपि प्रधान नायिका अत्र सा किमपि न वदति केवलं तस्याः सौन्दर्य लावण्य अङ्गसौष्ठवः नृत्ये तस्य पाठवः गीते अभिनये तत्सर्वं सर्वेषां मनांसि आकर्षन्ति। प्रधानपात्रम् अत्र अहं विदूषकस्य इत्येव चिन्तयामि यतः अत्र विदूषकस्य पात्रं किञ्चिदेव सः कृतवान् अस्ति। हास्यप्रसङ्गः यदा निर्णयविषये परिव्राजिका पृच्छति इदानीं भवतः पूर्वम् उक्तवान् किमपि अस्ति मम इत्यपि इदानीं वदतु इति यदा वदति सः ब्राह्मणस्य नमस्कार प्रणामः न कृतः इति परिस्थितेः गाम्भीर्यं किञ्चित् लघु हास्य
परिहासेन एवं करोति तद् अतिरिच्य अस्मिन् अंके द्वितीय अंके प्रधानतया सह आप्त मित्रवत् महाराजस्य मर्म सचिवः इति तद्दिने उक्तवती खलु अत्यंत आप्त मित्रं यथा आचरति तथा महाराजस्य मालविका दर्शने त्वरा अस्ति अनन्तरं अतीव उद्विग्नः तत्सर्वं दृष्ट्वा विदूषकः महाराजं प्रतिपदं जागरूको भव अन्येषां तत्रापि प्रधानतया धारिण्याः मनसि कोऽपि शंका न भवेत् तथा आचर इति वदति मालविकायाः लावण्यविषये तथैव शिल्प कलायां तस्याः चातुर्यमपि प्रशंसां करोति तत् सर्वं अग्रे अग्रिम सोपाने लाइक द हीरो एंड हीरोइन बोथ इट्स द सीड विच इज सोन इन द फर्स्ट एक्ट इट्स स्लोली डेवलप्ड इन दिस एक्ट एंड हीरो एंड हीरोइन बोथ विदाउट स्पीकिंग टू ईच अदर लाइक वी कैन दे कन्वे देयर फीलिंग्स विदूषकस्य विषये अत्र एकं सुभाषितं स्मरामि मित्रस्य विषये स्नेहः इत्युक्ते किम् इति एतत् सुभाषितं वदति दर्शने स्पर्शने वापि श्रवणे भाषणेऽपि वा यस्य द्रवत्यन्तरङ्गं स स्नेह इति कथ्यते इति अस्ति इत्युक्ते महाराजस्य अन्तरङ्गं सः अतीव समीचीनतया अवगच्छति तस्य इच्छानुगुणं सः यदिच्छति एषः कार्यरूपेण तत् करोति साहाय्यमपि करोति मित्रस्य विषये पापान् निवारयति तद् आपद्गतं च न जहाति सन्मित्रलक्षणमिदम् इति सुभाषितम् अस्ति गुह्यं निगूहति गुणान् प्रकटीकरोति आपद्गतं च न जहाति तत् सः स्वभावः गौतमस्य अर्थात् विदूषकस्य अस्मिन् अंके सुष्ठु ज्ञायते अग्रे अपि नाटक समाप्तेः पर्यन्तं विदूषकः मित्रस्य हस्तं न जहाति तस्य अतीव आप्तः भूत्वा कार्यं करोति इदानीं तृतीयाङ्कं पश्यामः तत्र किम् अस्ति इति अस्तु अङ्कप्रवेशात् पूर्वं अस्तु एषः प्रवेशकः इति प्रायः यदि भवन्तः इफ् यू हेव् टेकन् अ प्रिण्ट् औट् आफ् सम् आफ् द पी डि एफ् इन् फ्रम् द वेब् इण्टर्नेट् यू मस्ट् हेव् सीन् आल् दीस् डैलाग्स् आर् इन् प्राकृतम् The reason being, Praveshaka is, it is like a interlude between two ankas and it is only through Nicha Patras. Usually, Cheti, Paricharika, Etayoho, Eva Sambhashanam Bhavati. Purvam yat pravrittam, tasya sarvam rangamanche darshayitum na shakyate. Ataha, पात्रयोः सम्भाषणद्वारा इदानीं मालविकायाः स्पर्धा समाप्ता हरदत्तस्य शिष्यायाः स्पर्धा इतोपि न जातं तत्र स्पर्धा न जाता तद्विषये वक्तव्यम् अग्रे किं भवति इट्स् लैक् कनेक्टिङ्ग् पार्ट् आफ् डैलाग् बिट्वीन् द सेकेण्ड् एण्ड् द थर्ड् एपिसोड् द इन्स्यूयिङ्ग् पार्ट् एण्ड् वाट् एवर् हेस् हेपन्ड् like the concluding part of the second, continuation of the second act. So, samanyataya nicha patranam dvara eva bhavati etasya nama praveshika iti asya pashyamaha kim iti atra tatah pravishati parivrajikayaha paricharika paricharika iti te ya parivrajikayaha सेवां करोति स
सा रंगमञ्चं प्रविशति सा प्रेक्षकान् उद्दिश्य कथयति सो द पात्रास् दे इंट्रोड्यूस देमसेल्व्स दैट मींस शी नीड नॉट टेल एवरीथिंग आई एम सो एंड सो लाइक दैट थ्रू हर एक्शन व्हाट एवर शी हैज बीन ऑर्डर्ड टू डू एंड हू हैज ऑर्डर्ड एंड व्हाट इज शी गोइंग टू डू थ्रू दैट वी विल कम टू नो दैट सा परिचारिका आज्ञप्तास्मि भगवत्या भगवती इत्युक्ते परिव्राजिकात्र सा वदति परिव्राजिका माम आज्ञापितवती किमिति यथा सी लुक एट दिस यथा समाहितिके थ्रू दिस वी विल कम टू नो दैट हर नेम इज समाहितिका कदाचित् तस्याः नाम समाभृतिका इन डिफरेंट टेक्स्ट वर्शंस हर नेम इज डिफरेंट हियर इट इज समाहितिका अत्र संबोधनम् अतः यथा समाहितिके देवस्य सभाजनार्थं बीजपूरकं गृहीत्वा आगच्छ इति दैट टिल देयर इट इज डायरेक्ट स्पीच यथा फ्रॉम समाहितिके देवस्य सभाजनार्थं सभाजनम् इत्युक्ते गौरव समर्पणार्थं बीजपूरकं गृहीत्वा आगच्छ बीजपूरक इज दिस ग्वावा फ्रूट बीजैहि पूरितः भवति इति प्रायः तस्य मातुलिंग इति अन्य नाम अस्ति बीजपूरकं गृहीत्वा आगच्छ इति किमर्थं सा देवस्य सभाजनार्थं गच्छति महाराजं वा अत्रापि पाठांतरे सा धारिणी देवीं द्रष्टुं गच्छति इति अस्ति देवस्य इत्युक्ते अग्निमित्रस्य वा प्रायः राजमन्दिरं गच्छति तत्र एकः आचारः अस्ति रिक्तपाणिस्तु नोपेयात् राजानं देवतां गुरुं यदा महाराजस्य समीपं गच्छति अथवा मन्दिरं गच्छति अथवा गुरोः दर्शनार्थं गच्छति रिक्तपाणिः किमपि फलं वा यत्किमपि स्वीकृत्य एव गन्तव्यम् इति आचारः वदति अतः सा बीजपूरकफलम् उद्यानात् आगच्छतु इति उक्तवती तत्तावत् प्रमदवनपालिकां मधुकरिकां अन्विष्यामि अत्र प्रमदवनं प्रमदावनम् इत्यपि तत्र विकल्पः अस्ति प्रमदानां वनम् दिस् इस् द पर्सनल् गार्डन् अटाच्ड् टु द पालेस् प्रमदवनपालिका दिस् मधुकरिका हस् बीन् लुकिङ्ग् आफ्टर् दट् प्रमदवन तम् उद्यानवनं सा रक्षति मधुकरिकाम् अन्विष्यामि यतः तस्याः अनुमतिं विना किमपि अन्तः प्रवेशः अपि न शक्यते अनन्तरं फलमपि आनेतुं न शक्यते अतः मधुकरिका कुत्र अस्ति इति अत्रैव अन्विष्यामि सा कथम् अभिनयं करोति तत्रैव रङ्गमञ्चे कुत्र अस्ति मधुकरिका अस्तु तां पश्यामि परिक्रम्य सा एवमेव गच्छति तत्र रङ्गमञ्चे अवलोक्य मधुकरिकां पश्यति एषा तपनीय अशोकम् आलोकयन्ति मधुकरिका तिष्ठति सा मधुकरिकां तत्र पश्यति कुत्र अस्ति मधुकरिका तत्र तपनीय अशोक दिस् अशोक इज ऑफ थ्री काइंड्स रक्ताशोक नीलाशोक अनन्तरं स्वर्णाशोक तपनीय इज द सेम थिंग sometimes the same tree it can have two types of very red flowers and some golden yellow flowers also neela ashokah ativa viralah iti patitam maya tapaniya ashoka ashokam alokayanti tapaniya ashoka ityukte suvarnam api bhavati rakta ashokam api bhavati as a special tribe ashoka tree आलोकयन्ति मधुकरिका तिष्ठति प्रायः वृक्षस्य समीपे सा स्थितवती तां समाहितिका पश्यति यावद् इमां सम्भावयामि तस्याः समीपं गच्छामि इति सम्भावयामि इत्युक्ते ताम् उपसर्पामि उपसृत्य ततः प्रविशति उद्यानपालिका तत्र यदा एषा वदति
मधुकरिका अत्र अशोकवन समीपे इति अस्ति अस्ति इति सा समीपे आगच्छति उपसृत्य तस्याः समीपं गत्वा मधुकरिके अपि सुखस्ते उद्यानवन व्यापारः सुखस्त इत्युक्ते सुखः ते ते इति तत्र संधिः मधुकरिके अपि सुखस्ते उद्यानवन व्यापारः पश्यन्तु एते द्वावपि चेट्यौ इत्युक्ते परिचा एका परिचारिका अन्या उद्यानपालिका तथापि तयोः बहु दिनानन्तरं प्रायः दर्शनं तस्याः विषये सर्वं कुशलं वा सर्वं स्वस्थं वा इति उभयकुशलोपरि इति पदमस्ति खलु कुशलवार्तां पृच्छति अहो समाहितिका सखी स्वागतं ते सा अत्यन्त सन्तुष्टा अस्ति एतां दृष्ट्वा बहुदिनानन्तरं स्वागतम् इति वदति समाहितिका समाधिमतिका इति अस्ति नामानि भिन्नानि सन्ति तद्विषये चिन्ता मास्तु समाभृतिका इत्यपि अस्ति हला भगवत्याज्ञापयति अरिक्तपाणिना अस्मादृशजनेन तत्र भवती देवी द्रष्टव्या तद्बीजपूर्वकेण शुश्रूषितुम् इच्छामि इति सा वदति भगवती आज्ञापयति भगवती इत्युक्ते पुनः अत्र परिचारि परिव्राजिका अरिक्तपाणिः न अस्मादृशजनेन तत्र भवती देवी द्रष्टव्या अत्र धारिण्याः दर्शनार्थम् इत्येव अस्ति अरिक्तपाणिः हस्ते किमपि न स्वीकृत्य अरिक्तपाणिना अस्मादृशजनेन अस्मादृशजनेन इत्युक्ते किम् सा परिव्राजिका वदति अहं तु देव्याः धारिण्याः दर्शनार्थं गच्छामि रिक्तपाणिः गन्तुं न रिक्तपाणी गन्तुं न इच्छामि अतः अस्मादृशजनेन तत्र भवती देवी इत्युक्ते धारिणी देवी द्रष्टव्या तथा न द्रष्टव्या तद्बीजपूरकेण शुश्रूषितुम् इच्छामि तस्याः सेवाम् अथवा तस्याः दर्शनार्थम् एकं फलम् इच्छामि इति परिव्राजिका माम् उक्तवती आज्ञापयति अथवा उक्तवती ननु सन्निहितं बीजपूरकम् अत्रैव समीपे एव अस्ति सन्निहितम् इति सा वृक्षस्य समीपे नयति समाहितिकां ननु सन्निहितं बीजपूरकम् अत्रैव अस्ति पश्यतु तथा यदा सा वृक्षात् फलम् आचिनोति एवं तत्र अहं न जानामि तत्र रङ्गमञ्चे वृक्षः नास्ति फलमपि नास्ति तथापि अभिनयेन किमपि पताकहस्त इति वदन्ति तेन सा नटति यथा बीजपूरकफलम् एवम् अस्ति तत् फलम् एषा कथम् आचिनोति इति अभिनयेन करोति अनन्तरं यदा एवं एषा क्रिया भवति तस्मिन् समये एव तस्याः कुतूहलं राजप्रासादस्य विषयं श्रोतुं तस्याः कुतूहलम् अस्ति इदमिदानीं नाट्याचार्ययोः स्पर्धा जाता अस्ति किं जातं मालविका गणदासः विजेता वा हरदत्तः वा इति सा न जानाति प्रायः अतः सा पृच्छति कथय द्वयोः सङ्गीतकोपदेशनिमित्तम् अन्योन्यसङ्घर्षिणोः नाट्याचार्ययोः उपदेशं दृष्ट्वा कतरो भगवत्या प्रशंसिता इति सा पृच्छति अन्योन्यसङ्घर्षिणः सङ्घर्षिणः इत्युक्ते अन्योन्यस्पर्धायमानाः स्पर्धायमानौ द्वावपि नाट्याचार्यौ हरदत्तगणदासौ उपदेशम् इत्युक्ते शिक्षणं सङ्गीतकोपदेशनिमित्तम् इत्युक्ते तत्र नाट्यस्पर्धानिमित्तम् अन्योन्यसङ्घर्षिणोः नाट्याचार्ययोः स्पर्धानिमित्तम् एतयोः कतरः श्रेष्ठः इति कतर तस्य उपदेशः शिक्षणं श्रेष्ठम् इति स्पर्धा जाता दृष्ट्वा
कतरो भगवत्या प्रशंसितः भगवत्या परिव्राजिकया कतरः प्रशंसितः प्रशंसितः अथवा सम्मानितः पुरस्कृतः कः श्रेष्ठः इति निर्णीतः समाहितिका वदति द्वावपि किल आगमिनौ प्रयोग निपुणौ च किन्तु शिष्यानुगुण विशेषेण गणदासः उन्नमित उपदेशः द्वावपि किल आगमिनौ आगमिनौ इत्युक्ते अभिनव विद्यायां द्वावपि कुशलौ प्रयोग निपुणौ नाट्यशास्त्र ज्ञानिनौ प्रयोगे अपि निपुणौ अतः तत्र किम् अभवत् शिष्यगुण विशेषेण शिष्यानां यदा अत्र हरदत्तस्य शिष्या का इति पुनः तत्र अस्माकमेव अस्माभिरेव ऊहा करणीया अथवा कालिदास कीप्स इट एज अ सस्पेंस एंड द सस्पेंस दैट इज नेवर रिवील्ड शिष्यागुण विशेषेण गणदासः उन्नमित उपदेशः उन्नमितः इत्युक्ते ही हैज बीन अ बिट एलिवेटेड और उत्कर्षितः सः एव अधिकः इति निर्णयः दत्तः अथ मालविकागतं कौलीनं किमिति श्रूयते कौलीनं कौलीनं मीन्स गासिप तत्र तस्य पदं कथं प्राप्तम् इति किञ्चित् वक्तुम् इच्छामि कौ इत्युक्ते पृथिव्यां कु इति पृथ्वी भूमि अर्थ पृथिव्यां लीनम् इत्युक्ते दैट विच विल नॉट दैट विच विल नॉट स्टे फॉर अ लॉन्ग टाइम कुलीनस्य भावः कौलीनं भवति लोकापवादः यस्य अधिक सारः नास्ति तादृशं कौलीनं भवति तत्र लोकापवादः भवति लोकवार्ता भवति अतः सा पृच्छति अथ मालविकागतं कौलीनं किमिति श्रूयते अहम् एवं श्रुतवती किमपि मालविका महाराजस्य महाराजः मालविकायां अनुरक्तः एवं सर्वं श्रुतवती तत्सर्वं न वदति केवलं तेन पदेन तत्सर्वं व्यञ्जितं भवति ऐ हर्ड सम गॉसिप अबाउट मालविका दैट इटसेल्फ इज एनफ टू टेल फर्दर सा वदति बलवत् खलु साभिलाषः तस्यां भर्ता केवलं देव्या धारिण्याः चित्तं रक्षितुं अभिलाषदर्शने प्रभुतां न दर्शयति मालविकापि एतेषु दिवसेषु अनुभूतमुक्तेव मालतीमाला म्लायमाना लक्ष्यते अतः परं न जाने विसर्जय मां सी द ब्यूटी ऑफ दिस लास्ट सेंटेंस अतः परं न जाने ओह अहम किमपि न जाने मम कार्यमस्ति अहम गच्छामि त्वरा त्वरयामि इति सा वदति तत्पूर्वं क्षम्यतां किमपि अत्र कुत्रापि बलवत् खलु साभिलाषः तस्यां भर्ता तस्यां इत्युक्ते मालविकायां बलवत् खलु इत्युक्ते तस्याः इच्छा साभिलाषः मालविकायां तस्य अनुरागः अतीव अस्ति बलवान् अस्ति किन्तु सः कथम् आचरति केवलं देव्या धारिण्याः चित्तं रक्षितुं सा तु पट्टमहिषी धारिणी अतः तस्याः अग्रे स्व अनुरागं प्रदर्शयितुं न इच्छति यद्यपि सः अनुरक्तः सः महाराजः तादृशं गाम्भीर्यं सः रक्षति धारिण्याः चित्तं रक्षितुं सापि पत्नी खलु अतः तस्याः वेदनाम् अथवा चिन्ताम् अथवा ईर्ष्यां किमपि उत्पादयितुं न इच्छति अभिलाषदर्शने प्रभुतां न दर्शयति प्रभुताम् इत्युक्ते सः राजा यदि इच्छति
सः किमपि कर्तुं शक्नोति प्रभुता अस्ति प्रभुत्वम् अस्ति तस्य किन्तु सः तथा न करोति कथमपि सः अतीव तस्य स्वस्य उद्विग्नतां कथमपि गूढमेव स्थापयति अनन्तरं मालविका कथम् अस्ति मालविका अपि एतेषु दिवसेषु सर्वे मालविकायाः मालविकां दृष्टवन्तः पूर्वं यथा सा आसीत् तथा नास्ति इदानीं एतं परिवर्तनं सर्वे दृष्टवन्तः अतः सा वदति मालविका अपि एतेषु दिवसेषु इदानीन्तनदिवसेषु अनुभूतमुक्ता इव मालती माला अनुभूतमुक्ता प्रथमं मालती मालती इस् दट् कन्नडभाषया जाजि इति वदामः संस्कृतभाषायां तस्य अन्यनाम जाति जातिपुष्पम् इति अस्ति तद् अतीव कोमलं पुष्पं पुष्पेषु मालतीपुष्पम् अतीव कोमलम् अतः कथम् अस्ति सा इदानीं मालतीपुष्पं यदा शिरसि वयं धरामः अल्पे समये एव तद् अतीव म्लानं भवति पुष्पम् अतः अनुभूतमुक्ता मालती माला अतीव कोमलापि अस्ति सुन्दरी अपि अस्ति तस्याः मुखं म्लायमाना इट्स् वेरि विदर्ड् अतीव खिन्नता दृश्यते मुखे एतद् उक्त्वा एतावद् उक्त्वा सा वदति अतः परं न जाने अहम् अन्यत् किमपि ओ राजप्रासादविषयः महाराज राज्ञः विषयः अहं मम किं तत्र वक्तुम् अहम् अतः परं न जाने विसर्जय मां विसर्जय इत्युक्ते मम कार्यमस्ति अलो मी टु गो इति मधुकरिका एतत् शाखावलम्बि बीजपूरकं गृहाणा अस्मिन् समये शाखावलम्बि बीजपूरकं प्रायः सा दर्शयति अस्तु अत्र पश्यतु अतीव मधुर बीजपूरकफलम् अस्ति अत्र गृहाणा इति दर्शयति भवती एव तत्र आचिनोतु इति समाहितिका नाट्येन गृहीत्वा तदेव अत्र अभिनयेन सा नटति यथा सा फलं वृक्षात् स्वीकरोति हला त्वमपि इतो विपुलतरं साधुजनशुश्रूषायाः फलं लभस्व फलं दत्तवती खलु मधुकरिका अतः हला तदपि हला हञ्जे हले एतत् सर्वं सम्बोधनं परस्पर सम्बोधनं त्वम् अपि इतः विपुलतरं साधुजनशुश्रूषायाः फलं विपुलतरम् इत्युक्ते इतोपि श्रेष्ठं भवती मह्यं फलं दत्तवती अतः विपुलतरम् इत्युक्ते इतोपि सुन्दरतरं साधुजनशुश्रूषायाः फलम् इदानीं परिव्राजिका फलम् इच्छति भवती फलं दत्तवती अतः एतस्य प्रत्युपकाररूपेण भवत्याः अपि अतीव शुभं भवतु फलं लभस्व इति एषा वदति इट्स् जस्ट् एटिकेसि प्रस्थिता सा समाहि उभावपि एषा वदति समाहितिका अहं गच्छामि इति मधुकरिका अपि सा एस् शी स्टार्टेड् टु गो सखी सममेव गच्छामः ममापि कार्यमस्ति इति सममेव मिलित्वा अहमपि भवत्या समं भवत्या साकमेव आगच्छामि सममेव गच्छामः अहमपि एतस्य चिरायमाणकुसुमोद्गमस्य तपनीयाशोकस्य दोहदनिमित्तं देव्यै विज्ञापयामि सा धारिणी देव्यै अशोकविषये किमपि वक्तुकामा अस्ति अतः सा वदति अहम् अपि एतस्य चिरायमाणकुसुमोद्गमस्य तपनीय अशोकस्य अशोकस्य अहम् अनन्तरं वदामि दोहदविषये अशोकविषये सर्वम् अत्र केवलम् अर्थं वदामि दिस् चिरायमाणकुसुमोद्गम इस् ब्लूमिङ्ग् चिरायमाण इस् बहु कालात् अत्र अस्मिन् तपनीय अशोकवृक्षे रक्ताशोकवृक्षे पुष्पाणि न विकसितानि अतः दोहदं करणीयं दोहदक्रियां वदामि फर् दट् दोहद इस् अ रिचुअल् दट् इस् डन् फर् ट्रीस्
दोहद निमित्तं देव्यै विज्ञापयामि अहं गत्वा धारिणी देवे एतां वार्तां वदामि यतः अशोकस्य दोहदं करणीयम् इति सा मधुकरिका वदति। समाहितिका युज्यते अधिकारः खलु तव अस्तु भवती तु उद्यानपालिका अतः भवती एव एतत् सर्वं भवत्या एव एतत् सर्वं करणीयम् अस्तु गच्छावः इति निष्क्रान्ते उभे अपि निष्क्रान्ते अत्र प्रवेशकः समाप्यते। अत्र दोहद विषये वक्तुम् इच्छामि कालिदासस् दिस् थिंग् इस् अ वेरी इको फ्रेंडली पोएट् तद्वयं बहुत्र पश्यामः यद्यपि अत्र तथा अधिकं नास्ति अत्र तृतीय अंके किम् अस्ति इत्युक्ते एतद् दृश्यं अधिकतया प्रमदवने एव सर्वम् अस्ति प्रथम द्वितीय अंके राजप्रासादः आसीत् तथा नाट्य प्रेक्षागृहं तत्र संगीतशाला आसीत् अस्मिन् अंके तु अधिकतरं प्रमदवने एव एतत् सर्वं संभवति। सो दिस् ऐ वांट टू टेल यू अबाउट दिस् दोहद क्रिया how different trees I had noted down somewhere how different trees respond and the beautiful astu mama astu agrima eta kakshayam vadami astu atra praveshakah samapyate agre pashyamah kim iti and actually dohada is a ritual wherein just as this pregnant women have craving even these trees and each tree aham etat pathami sma ekaika vrikshasya api bhinna bhinna kriya asti ekasya yuvati so she is very lightly she touches her left very decorated left foot to the tree and sometimes she embraces the tree depends on the tree dohada kriya bhinna bhinna vrikshanam bhinna bhinna reetya asti ekatra kevalam ikshanena sundaryah ikshanena eva vriksham pushpitam bhavati pushpam vikasati ashokavanasya dohadam alankrita salankrita kanya पादस्पर्शं करोति कदाचित् आलिंगनं करोति कुरवक द ट्री कुरवक इज कुरंटक इत्यपि तस्य अन्य नाम अस्ति वी कॉल गोरंट दिस मेहंदी ट्री आई थिंक बट मेहंदी इज एक्चुअली इज नॉट अ ट्री इट्स अ श्रब बट हियर कुरवक वृक्षः इत्येव अस्ति तत्र उल्लेखः दैट रिक्वायर्स द एम्ब्रेस ऑफ अ ब्यूटीफुल कन्या लाइक दिस डिफरेंट ट्रीज हैव डिफरेंट एंड वसंतोत्सवः सर्वत्र वसंतोत्सवे डोलोत्सवः युवतयः श्रृंगार तेषां श्रृंगार मासः सः माधव मासः इत्यपि अस्ति अतः सर्वत्र उत्सवः एव वृक्षाणां तु यत्र पुष्पाणि न सन्ति एषा it is just to elevate the spirits and it's like a ritual it is done and tadanantaram tad pushpitam bhavati iti atra maharajah pravishati pramadavanam tatah pravishati kamayamanavasto raja vidushakah cha kamayamanavasta ityukte tasya manasi malavikam prati anuragah asti and
अतीव इट्स सॉर्ट ऑफ लव सिक स्टेट हैज बीन क्रेविंग फॉर हर साइट राजा अनंतरम विदूषकः च आत्मानं विलोक्य आत्मानं विलोक्य महाराजा स्व शरीरं विलोक्य स्व दशां तादृशीं दशां विलोक्य एवं वदति शरीरं क्षामं स्याद् असति दयितालिंगन सुखे भवेत् सहस्रं चक्षुः क्षणमपि न सा दृश्यत इति तया सारंगाक्ष्या त्वमसि न कदाचित् विरहितं प्रसक्ते निर्वाणे हृदय परितापं वहसि किम्। पुनरेकवारं पठामि। शरीरं क्षामं स्याद् असति दयितालिंगन सुखे भवेत् सहस्रं चक्षुः क्षणमपि न सा दृश्यत इति तया सारंगाक्ष्या त्वमसि न कदाचित् विरहितं प्रसक्ते निर्वाणे हृदय परितापं वहसि किम्। अन्वयं पठामि। अत्र संदयः स्यात् असति। एकवारं पठामि। शरीरं क्षामं स्यात् असति दयितालिंगन सुखे। दयिता आलिंगन सुखे इति यद्यपि अस्ति समासः अतः तत्र पदच्छेदः मास्तु। दयितालिंगन सुखे भवेत् सहस्रं चक्षुः क्षणम् अपि न सा दृश्यते इति तया सारंगाक्ष्या त्वम् असि न कदाचित् विरहितं प्रसक्ते निर्वाणे हृदय परितापं वहसि किम्। अन्वयं पश्यामः। दयितालिंगन सुखे असति शरीरं क्षामं स्यात्। पुनरेकवारं वदामि। दयितालिंगन सुखे असति शरीरं क्षामं स्यात् सा क्षणम् अपि न दृश्यत इति सा क्षणम् अपि न दृश्यत दृश्यत इति चक्षुः सहस्रं भवेत्। द्वितीयपदं पुनः वदामि। सा क्षणम् अपि न दृश्यत इति चक्षुः सहस्रं भवेत्। अनन्तरं त्वं तया सारंगाक्ष्या कदाचित् विरहितं न असि। पुनः एकवारं त्वं तया सारंगाक्ष्या कदाचित् विरहितं न असि। निर्वाणे प्रसक्ते परितापं किं वहसि। अत्र क्षम्यतां हृदय इति अस्ति खलु तत् द्वितीयपादानन्तरं योजयतु। इदानीं द्वितीयार्धं पुनः वदामि। प्रायः 13 त्रयोदशपर्यन्तं संख्या कृता। अनन्तरं हृदयम् उद्दिश्य हृदयं सम्बोध्य वदति। हृदय त्वं तया सारंगाक्ष्या कदाचित् सर्वम् अन्यत् सर्वं समानमेव। केवलं द्वितीय श्लोकस्य प्रथमार्धानन्तरं प्रथमपदं हृदय इति योजयन्तु। हृदयम् उद्दिश्य वदति तदा तत्र इति अहं प्रथमम् आङ्ग्ल अनुवादं पठामि यतः अनन्तरम् अतीव सुलभं भवति एकवारं तस्य स्थूलपरिचयः भवति चेत्। द बाडी मे बी लीन् वेन् इट् हेस् नाट् ओब्टैन्ड् द प्लेजर् आफ् एम्ब्रेसिङ्ग् द बिलवेड् My eye may be filled with tears
for the reason that she is not to be seen by it even for a moment. So first line is about his own body, which was very healthy so far. Tasya vishaye vadati. Dvitiyam netrayoho vishaye. My eye may be filled with tears for the reason that she is not to be seen by it even for a moment. But you, my heart, hrudaya, but you are not separated for a single instant from that fawn-eyed one, Harinakshi, that Sarangakshi, fawn-eyed one. Why then do you suffer anguish when the highest bliss is ever near there? अत्र पश्यामः किमिति शरीरं क्षामं स्याद् तत्र दयिता लिंगन सुखे दयिता का कांता दयिता एतत् सर्वं मालविका उद्देश्य वदति दयिता लिंगन सुखे शरीरस्य किं दयिता लिंगन सुखे असति स्याद् शरीरं क्षामं यदि महाराजस्य देहस्य विषये प्रथमं वदति किमर्थं तस्य देहस्य खेदः अथवा दुःखम् इत्युक्ते दयितायाः आलिंगन सुखं नास्ति इति द बॉडी इट हैज इट्स वेरी लीन क्षामम् इत्युक्ते क्षीणं जातम् इति असति इन हर एब्सेंस दयितायाः दयितालिंगन सुखे असति कांतायाः आलिंगन सुखम नास्ति इति शरीरं क्षामं तत्तु ज्ञायते शरीरस्य क्षीणता जाता अनन्तरं सा क्षणमपि न दृश्यते इति चक्षुः सहस्रं भवेत् किं तस्याः दर्शनमपि नास्ति पुनः मालविकायाः दयितायाः अथवा कांतायाः दर्शनं नास्ति क्षणमपि इदानीं तद्दिने नाट्य स्पर्धायां दृष्टवान् अनन्तरं अहं कदाचित् तां न दृष्टवान् इति नेत्रं सहस्रं भवेत् अस्रम् इत्युक्ते टियर्स् अश्रु अश्रूनि द टियर्स् मैट् हव् वेल्ड् इन् मै ऐस् तस्य आशयः कः इत्युक्ते हृदयस्यापि अतीव उद्विग्नता अस्ति खलु अतः हृदयम् उद्दिश्य वदति वै शुड् यू फील् दिस् आङ्ग्विश् वै आर् यू पेन्ड् वेन् यू हाव् नाट् बीन् हृदये एकक्षणमपि न विरहितम् मालविकायाः मालविकया कदाचित् न विरहितम् अथवा पृथग् न जातम् अतः हृदय कदाचित् सारङ्गाक्ष्यातया त्वं न विरहितं सारङ्गाक्षी सारङ्गः इत्युक्ते हरिणः हरिणाक्षी इत्युक्ते सुन्दरी इति सारङ्गाक्ष्या त्वं कदाचित् पृथग् न यु हाव् नाट् बीन् सेपरेटेड् इवन् फर् अ सिङ्गल् मोमेण्ट् प्रसक्ते निर्वाणे एवं सति निर्वाणे अस्मिन् प्रसङ्गे किं परितापं वहसि वै आर् यु भवतः किमर्थं परितापः सन्तापः किमर्थम् इति पृच्छति आत्मानम् एवं किमर्थं परितापं धारयति इति एवं पृच्छति आत्मानं पृच्छति विदूषकः तत्रैव अस्ति आगच्छति मित्रं पश्यति महाराजस्य दुरवस्था इत्युक्ते विरहावस्थां दृष्ट्वा सः अलं भवतो धीरतां मुञ्जित्वा परिदेवितेन परिदेवनम् इत्युक्ते शोचनम् अथवा शोकाचरणं भवतः धीरतां मुञ्जित्वा धीरता इति मनस्थैर्यं महाराजस्य परिदेवितेन किमर्थम् एवं विलापं करोति दृष्टा खलु मया तत्र भवत्या मालविकायाः प्रियसखी बकुलावलिका सः किमपि उपायं कृत्वा आगतवान् अस्ति अतः सः महाराजम् एवं सान्त्वयति पूर्वमपि सः उक्तवान् आसीत् भवान् आतुरः इव दृश्यते वैद्यमपि इच्छति औषधमपि इच्छति एवं मास्तु मनस्थैर्य किञ्चित् स्थिरो भव इति एवम् इत्यादिकम् उपदेशं कृतवान्
तथापि महाराजस्य एषा दशा जाता अतः भवतः धीरता मुञ्चित्वा परिदेवितेन अलमिति पुनः वदति दृष्टा खलु मया तत्र भवत्या मालविकायाः प्रियसखी बकुलावलिका अहम् मालविकायाः प्रियसखीं बकुलावलिकां दृष्ट्वा आगतवान् अस्मि सः महाराजम् एवं वदति श्राविता च तमर्थं भवता यः सन्दिष्टः भवदाशयः भवतः मनसि यदस्ति तद् अहं बकुलावलिकां निवेदितवान् इति तद् विदूषकस्य वाक्यं श्राविता च अहं तस्यै सर्वं भवतः मालविका विषये अनुरागं यदि तस्याः अपि अस्ति वा एतत् सर्वम् एतद् विषये अहम् उक्तवान् अस्मि महाराजः पृच्छति ततः किम् उक्तवती तस्य अतीव कुतूहलः किम् उक्तवती बकुलावलिका विज्ञापय भर्तारम् एतद् बकुलावलिकायाः वाक्यानि डैरेक्ट् स्पीच् आफ् वाट् बकुलावलिका टेल्स् विज्ञापय भर्तारं भवतः अथवा राजानं निवेदय अनुगृहीतास्मि अनेन नियोगेन नियोगम् इत्युक्ते तत्र महत् कार्यम् अनुगृहीतास्मि अनेन नियोगेन शी इस् वेरि हेपी एण्ड् शी सीम्स् हर् सेल्फ् टु बि वेरि प्रिविलेज्ड् दट् द किङ्ग् हेस् सेण्ट् वर्ड् थ्रू विदूषक टु फैण्ड् औट् वाट् वाट्स् हेप्निङ्ग् इन् मालविकास् मैण्ड् अनुगृहीतास्मि अनेन नियोगेन एतेन महत्कार्येण अहमपि आत्मानं भाग्यशालिनीं मन्ये किन्तु सा तपस्विनी देव्याधिकतरं रक्ष्यमाणा नागरक्षितो मणिरिव न सुखं समासादयितव्या किन्तु तस्याः असहायकतां सा वदति सा तपस्विनी इति अत्र अन्य अर्थः अस्ति विरहतापे सा तत्रैव विरहे तपमाना अस्ति इति अर्थे तपस्विनी देव्याः अधिकतरं रक्ष्यमाणा पूर्वं एषः विदूषकः उक्तवान् नयनमधु इति उक्त्वा मक्षिकापि समीपे एव अस्ति इति धारिणीदेव्याः विषये उक्तवान् अत्र अन्यम् एकं वदति नागरक्षितो मणिरिव अत्र किमपि एक कथा वा तद् जस्ट् सम् दिस् थिङ्ग् वै दिस् स्नेक्स् संस्कृतकाव्येषु तत्र नागस्य फणौ एव मणिः रत्नम् अस्ति इत्यपि अस्ति अथवा यत्र नागः सर्पः अस्ति अधोभागे निधिः मणिरिव इत्यपि अस्ति पाठान्तरे निधिः इत्यपि अस्ति नागरक्षितः निधिः इत्युक्ते एषा कथा अस्ति कथा इति न प्रसङ्गः अस्ति एकः अतीव कृपणः आसीत् सः स्वस्य धनं सः अपि न अनुभूतवान् अन्येभ्यः दानमपि दत्तवान् यो न ददाति न भुङ्क्ते तस्य तृतीया गतिर्भवति इति सुभाषितमस्ति खलु धनस्य विषये सः स्वयमपि न अनुभूतवान् दानमपि न कृतवान् अनन्तरं सः मृतः जातः अग्रिमजन्मनि सः एव सर्पः भूत्वा अग्रिमजन्मनि सः सर्पः इति जातः अनन्तरं स्वस्य तदा किम् अभवत् तस्य निधिः भूगर्भे जातः अतः सः सर्वदा सर्पः भूत्वा स्वस्य निधेः रक्षणं करोति अतः सर्पः पूर्वस्मिन् जन्मनि कृपणः आसीत् इति एकत्र पठितवती सा कथा इति न केवलं प्रासङ्गिकरूपेण अत्र वदामि अतः देव्या अधिकतरं रक्ष्यमाणा पूर्वमपि रक्षणम् आसीत् किन्तु यदा धारिण्याः मनसि महाराजस्य मनोविकारः इत्युक्ते मालविका विषये प्रीतिः अस्ति
अनुरक्तः अस्ति इति जाता इदानीम् अधिकतरं जातम् अधिकतरं पूर्वं यदासीत् तद्विगुणितं रक्षणविधानं सर्वं नागरक्षितः मणिरिव तत्र उपमा अस्ति कथं सा मालविकायाः विषये जागरूका अस्ति यथा नागः सर्पः निधिं रक्षति अथवा नागरक्षितो मणिः इति यदि स्वीकुर्मः सर्पस्य फणौ तत्र मणिः अस्ति अतः तत्र गन्तुमपि बहु कष्टं दशति सर्पः विषयुक्तः सर्पः दशति अतः जनाः यद्यपि मणिम् इच्छन्ति तत् स्वीकर्तुं समीपं न गच्छन्ति मणिः इत्यपि साधु एव निधिः इत्यपि उभावपि साधु एव न सुखं समादाय समासादयितव्या इत्युक्ते तस्याः किम् अस्ति इदानीं पराधीना सा तस्याः यद्यपि महाराजस्य विषये अनुरागः अस्ति तथापि तत् प्रकटितुं सा अशक्ता समासादयितव्या सुखं न समासादयितव्या सुखं न प्राप्तुं शक्या तथापि घटिष्या इति तथापि एवम् एवम् अस्ति स्थितिः तथापि घटिष्ये इत्युक्ते अहं कथमपि प्रयत्नं करोमि इति वदति का वदति बकुलावलिका विदूषकम् उद्दिश्य वदति महाराजः पुनः तस्य तु विरह विलापः एव अत्र भगवत् संकल्पयोने प्रतिबन्धवस्त्वपि विषयेषु अभिनिवेश्य तथा प्रहरसि यथा जनोयं कालान्तरक्षमो न भवति तत्र मन्मथस्य विषये यतः सः कामदेवः तस्य पश्यतु कथम् अस्ति तस्य इति भगवत् संकल्पयोने संकल्पयोनि संकल्पयोनि इत्युक्ते मनस्संकल्पे एव सः जन्म प्राप्नोति जातः मनसि जा मनोभव इत्यादि नामानि सन्ति खलु मन्मथस्य भगवत् संकल्पयोने भगवन् संकल्पयोने हे मन्मथ प्रतिबन्धवत् स्वपि विषयेषु प्रतिबन्धवत्सु विषयेषु इत्युक्ते बहु विघ्नाः सन्ति अत्र एतादृश प्रतिबन्धः इत्युक्ते विघ्नम् प्रतिबन्धवत्सु अपि विषयेषु अभिनिवेश्य भवान् जानाति मम दशां मालविका अतीव सुलभतया न प्रापणीया इति तथापि तस्यां मम मनः अत्र अस्ति अभिनिवेश्य इत्युक्ते अत्यन्त अन्तः मनसि तत् स्थापयित्वा तथा प्रहरसि कथं भवान् प्रहरति यथा आजनयं कालान्तरक्षमो न भवति अतीव बलवान् भवान् पुष्पबाण इत्यादि भवतः विशेषणानि सन्ति तथापि कालान्तरक्षमः इत्युक्ते अतीव विलम्बं किञ्चिदपि न सहते अहं पुट् मी टु सच् अ स्टेट् वेर् ऐ केनाट् बेर् दिस् पाङ्क्स् आफ् सेपरेशन् कालान्तरक्षमः न भवति सविस्मयं तस्य मन्मथविषये कथम् एषः एवं कार्यद्वयं विरुद्धकार्यद्वयम् एवं करोति इति विस्मयं प्रकटयति क्व रुजा हृदयप्रमाथिनी क्वचते विश्वसनीयम् आयुधं मृदु तीक्ष्णतरं यदुच्यते तदिदं मन्मथ दृश्यते त्वयि प्रश्नाः सन्ति वा क्व रुजा हृदयप्रमाथिनी क्वचते विश्वसनीयम् आयुधं मृदु तीक्ष्णतरं यदुच्यते तदिदं मन्मथ दृश्यते त्वयि क्व इति कुत्र इत्येव किञ्चित् विशेष सन्दर्भे कुत्र इति पदस्य स्थाने क्व इति पदं भवति अस्तु प्रश्नान् पश्यामः अनन्तरं यदि समयः अस्ति बीजपुरं ग्वावा फ्रूट् न अत्र
नाटकस्य पाठ्यभागे पाठांतराणि बहूनि सन्ति कुत्रचित् महाराजस्य दर्शनार्थं गच्छामि इति वदति प्रायः सा महाराज्ञीं तोषयितुम् इच्छति परिव्राजिका अतः इट इज नॉट अ टाइपो देवः देवी इति सा देवदर्शनार्थम् इति एकत्र वदति राजप्रासादे उभावपि स्तः अतः तद् दोषः न एकत्र देवः अस्ति कुत्रचित् पुस्तकेषु उभयत्र देव्याः भगवत्या तत्र भवत्या धारिण्या इत्येव अस्ति तद् दोषाय न अतः चिन्ता नास्ति स एव पुनः तद्दोषः इति न कुत्रचित् किं भवति इन् आल् दीस् एडिशन्स् डिफ्रेण्ट् लैक् देर् इस् नो सच् क्रिटिकल् एडिशन् सच् थिङ्ग् सो कुत्रचित् तथा अस्ति अनन्तरं कदाचित् तदेव तत्र दोषं न मन्ये प्रायः एकत्र तथा वदति अन्यत्र देवी इति वदति अस्तु अत्र अन्वयक्रमं वदामि अस्य मन्मथ मन्मथ इति प्रथमं पदं मन्मथ हृदयप्रमाथिनी रुजा क्व हृदयप्रमाथिनी रुजा क्व ते विश्वसनीयम् आयुधम् च क्व प्रथमपदेव च इत्यपि अत्र अस्ति अत्र अस्ति सो अतः मन्मथ हृदयप्रमाथिनी रुजा क्व च इति अनन्तरं द्वितीयवाक्यस्य आरम्भे अपि योजयितुं शक्यते विश्वसनीय ते विश्वसनीयम् आयुधम् च क्व मृदु तीक्ष्णतरं उच्यते यत् मृदु तीक्ष्णतरं उच्यते यत् तत् इदं तदिदं त्वयि दृश्यते मृदु तीक्ष्णतरं यदुच्यते यत् उच्यते यत् तदिदं मन्मथ दृश्यते त्वयि दृश्यते अहम् आङ्ग्लानुवादं पठामि अनन्तरं सुलभं भवति ओ रिवियर्ड् गाड् आफ् लव् मन्मथम् उद्दिश्य वदति बार्न् आफ् द मैण्ड् सङ्कल्पयोने इति उक्तवान् खलु सः विस्मयं तस्य स्वभावं दृष्ट्वा महाराजा विस्मितः भवति अतः सः वदति वेर् इस् द हार्ट् टार्चरिङ्ग् अगोनि अण्ड् वेर् लैक् वन् आन् वन् हेण्ड् वेर् आन् वन् हेण्ड् is the heart torturing agony and where on the other hand is your gentle weapon saha kusuma yudha kalu tatha gentle weapon which consists of flowers what is said as being soft and exceedingly sharp as well here that is yat idam uchyate both are in you, O God of love. Punareka varam patami, O Manmatha. Where on one hand is the heart torturing agony and where on the other is your gentle weapon? What is said as being soft and exceedingly sharp as well here, that means what has been told here, in you, that means it ends like this mridu teekshnataram yad uchyate what has been told as mridu and teekshna the combination of mridu and teekshna tad idam tvai drishyate that I'm seeing in you he is telling manmatha kevalam etasya tatparyam uktva anantaram agre agrima avadho vadami so manmatasya karyam kim एकं तु हृदये प्रीतिम् उत्पादयति सः मनसि यस्य विषये प्रीतिः उद्भवति कामबाणः इति वदामः विषदिग्धः कामबाणः इत्यपि उक्तवान्
हृदय प्रमाथिनी एतद् कथम् अस्ति कल्लोलिनी हृदय सागरे तरंगान् अथवा कल्लोलम् उत्पादयति एतेन किं भवति पीडा भवति अनन्तरं विश्वसनीयम् आयुधं विश्वसनीयम् इत्युक्ते किं वेरी वेरी ट्रस्ट वर्दी वेपन व्हाट इज हिज ट्रस्ट वर्दी वेपन द फ्लावर बिकॉज ही इज कुसुमायुधः पुष्पायुधः पुष्पस्य स्वभावः कथं भवति अतीव मृदु भवति एकत्र मृदु स्वभावं दर्शयति अन्यत्र हृदय कल्लोलं उत्पादयति एवं मृदु तीक्ष्णतरं वेरी वेरी कॉन्ट्रास्टिंग कैरेक्टर्स यू आर एग्जिबिटिंग इन यद् उच्यते मृदु तीक्ष्णतरं हैव हर्ड अबाउट थिंग्स विच आर सॉफ्ट एज वेल एज वेरी शार्प विच आई हैव हर्ड तत् इदं त्वयि दृश्यते व्हाट एवर आई हैव हर्ड ऑफ द कॉम्बिनेशन ऑफ दीज टू कॉन्ट्रास्टिंग कैरेक्टर्स आई एम सीइंग इन यू एवं विस्मयं प्रकटयति मन्मथस्य विषये अस्तु अन्यत् किम् अस्ति प्रश्नः प्रश्नः न दोहद क्रिया इदानीं वैज्ञानिक क्षेत्रे निरूपिता वा न जाने भगिनी भगिनी वा अहम् न जाने वी हैव टू एंड इवन वन मोर दिस आई वाज टेलिंग ओनली इन थर्ड एक्ट इज अबाउट नाट्य शास्त्र मेनली बट योर सेकंड एक्ट क्षम्यताम् The third act has very very so many interesting things. Kalidasa kevalam ekasmin pade vadati. I have been trying to justify those words. I am trying to collect as much information as possible. And even about this dohada, I do not know. If anybody can help, anyone of you, if you know more about trees, their behavior, whether this dohada is really even to this day practiced. You can definitely share those details with me but in ancient Indian this thing like especially in Sanskrita kavyas dohadasya ativa dohadasya vishayah pramukhataya agachati eva ataha tad vishaye aham tu adhikam na janami kintu bhinna bhinna vrikshanam dohada karyam api bhinna ritya kriyate iti aham patitavati तद वदामि तस्मिन् विषये यदहं जानामि तद् वदामि किन्तु एतद् इदानीमपि क्रियते वा तद् विषये न जानामि कृपया यदि भवन्तः जानाति भवत्सु यः कोऽपि जानाति अस्मिन् विषये अधिकं कृपया अत्र तद् विचारविनिमयेन एव अस्माकमपि ज्ञानं वर्धते समापयामः शान्तिमन्त्रेण सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः आई हैव बीन टेलिंग यू इट्स माय हंबल अटेम्प्ट टू टीच दिस मालविकाग्निमित्र अहम् तु अत्र अत्यंत निष्णाता वा कुशला वा आई एम नॉट आई डोंट थिंक मायसेल्फ टू बी एन अथॉरिटी टू टॉक अबाउट कालिदासा व्हाट एवर आई हैव बीन डूइंग इज ओनली विद द हेल्प ऑफ बुक्स दैट आई हैव एंड सम लेक्चर्स दैट आई हैव हर्ड आई एम ट्राइंग टू डू सम जस्टिफिकेशन टू द टीचिंग एंड व्हाइल डूइंग सो इफ आई ओमिट एनी माइन्यूट डिटेल डेफिनेटली यू कैन शेयर इट if you tell me you can unmute and speak or you can send it in email I will read it so it can be any such this thing any detail that comes from you I am welcome and dhanyavadah kripaya tat sankochah mastu if you know anything extra about this please share with me astuva dhanyavadah shubharatri